देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुक्तिं ददातु मे शुक्तिवासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमूर्तिं च सर्वान् निर्नुद मे गृहात् अन्धद्वारां दुरादर्शां नित्यपुष्टां करेशिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियम् मनसः काममागोतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयश्रीं श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजं तु स्निग्धानि चक्ले तव समे गृहे देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करिणीं न्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मम